भक्तिकाण्डम् अथ एकोनविंशोऽध्यायः। भक्तिमहिमावर्णनम्। नामधारक उवाच। कर्मयोगं ज्ञानयोगसहायं चित्तशोधनम् उक्त्वापि भगवान् कस्माद् भक्तियोगं जगौ वद। सिद्ध उवाच। भक्तिरेवानुत्तमात्र सर्वसाधनकारिणी कर्मज्ञस्याप्यभक्तस्य मोघं कर्मेत्यथा ब्रवीत्। त्रिभिर्योगपथैरेव परस्परसहायकैः ब्रह्माद्वन्द्वं समं शान्तं गम्यते नैकयोगतः। श्रद्धालुः सात्विको भक्तो नितरां भगवत्प्रियः सकार्ममपि तद्भिन्नं शश्वत् क्षिपति दुर्भवे। कर्मण्यकर्म यः पश्येदकर्मण्यपि कर्म यः स लोके भक्तिमान् धीमान् मुच्यते कर्मबन्धनात्। भक्तियोगमयं तस्य भक्तिगम्यस्य चेष्टितं शृणु तस्मिन् दृढा भक्तिः पूता यच्छ्रवणाद् भवेत्। भिक्षां सशिष्य गुरव एकैकः प्रत्यहं ददौ भास्कराख्यो द्विजो दीन आययौ तत्र भक्तिमान्। आदाय गुरवे भिक्षां दातु कामो गुरुप्रियः सत्रिपुं भुक्तिपर्याप्तं तण्डुलादिकमापतं। तद्दिने केनचिद्दत्ता भिक्षा श्रीगुरवे वरा। शिष्यभक्तयुजे तत्र सोऽपि भोक्तुं ययौ द्विजः। सायमेत्यमठे भिक्षाद्रव्यमादाय सद्विजः सुष्वापैवं त्रिमासं स तत्र तस्थौ सुभाविकः। तं तत्रोपहसन्ति स्म प्राप्य स्वल्पान्नतो गुरुं। भिक्षां दातुं प्राज्यशिष्यं पुष्णाति स्वमितीतरे। तज्ज्ञात्वा तं प्रभुः प्राह भक्तियोगविधित्सया। द्राङ्मे स शिष्यभक्ताय भिक्षां देह्यद्य भाविक। तच्छ्रुत्वा हृषितः शाकसिता दुग्धघृतादिकं स आनीय स्वयं पाकं कर्तुमारेभ उत्तमम्। दातुं तदान्यमप्युत्कं भिक्षां देहिष्व इत्यजः। तं निवार्याह्वयाशेषान् भोक्तुमित्याह भास्करम्। तच्छ्रुत्वाप्याह्वयत्तान् स त ऊचुर्लज्जसेन किं पक्तान्न कणतुल्यान्नः किमाहूय करिष्यसि। तच्छ्रुत्वैत्यगुरुं तत्स शशंस भगवांस्तदा। आनयित्वात्र भोक्तव्यं सर्वैरित्याह तान् गुरुः। शङ्किता अपि तद्वाक्यात् तूष्णीं स्थित्वा बहूनि ते। निर्माय भुक्तिपात्राणि सर्वे स्नात्वा ययुः पुनः। शाट्येशस्याज्ञयाच्छाद्य सिद्धान्नं तीर्थमन्त्रितं सहान्यैः षड्विधं सोदाद् गुरवे ब्राह्मणैः सह। भक्तान् शिष्यान् स तत्रत्यां स्त्र्यपत्येष्टयुजो द्विजान्। गुरुं चेष्टं सुखं भोक्तुं प्रार्थयामास सादरम्। परमान्नान्नपौल्याज्यसूपशाकादिषड्रसैः षोढान्नममितं नीतं त्रिपुं पर्याप्तपाकतः। नीत्वापि भोक्तृभ्यो दत्तं तत्र तु पूर्ववत्।
नाप्यल्पं दातृभिस्तष्टं चेष्टा भगवतस्त्वियं भुक्तं सशेषमाकण्ठं तृप्ता स्मोलमिति द्विजाः उक्त्वोत्तस्थुः सहाजेन ततो गुर्वाज्ञयाङ्घ्रिजान् हीनांश्चाहूयतेभ्योऽदात् कामं नान्नं व्यहीयत पशुपक्षिमृगादिभ्यः प्रकामं स उपानयत् न शिष्टास्तत्र केऽपीति श्रुत्वा भुक्त्वा तदाज्ञया यादोभ्योदात् स शेषान्नं तदा निःशेषतां ययौ माधुर्यं सुरसान्नस्य दुर्लभं ह्यमृतान्धसां स्वप्नेऽपि न श्रुतं रुच्यं तृप्तिरेषाप्यलौकिकी प्राक्पार्थसङ्कटेरण्ये निशीथेदात् स्वमायया ऋषिभ्योऽन्नं हरिरिति श्रुतं दृष्टं त्वदोऽत्र तु नृणां चतुस्सहस्राणि भुक्तानि स्वल्पपाकतः जीवा अगणिता भुक्ता माया तर्क्येयमीशितुः भास्करोऽयं प्रियो भक्तो यत्प्रसादोऽस्य नान्यके त्रिमासं सर्वदा तेन पादसंवाहनादिभिः श्रद्धा भक्त्यैव भगवान् सेवितस्तत्फलं त्विदम् इत्युक्त्वान्ये नराः प्रेम्णा तुष्टुवुः श्रीगुरुं परं दत्त्वा प्रभुर्भास्करमीप्सितं वरं प्रस्थापयामास गृहाय सद्विजः ईशप्रसादात् सकलार्थयुग्ययौ सायुज्यमन्ते दृढभक्तियोगतः शृण्वन्यदप्यद्भुतमीशचेष्टितं गङ्गाह्वया तत्र तु षष्टिवत्सरा साध्वीवशानच्च परेशमन्वहं भक्त्यैकदोचे स तु तां किमिच्छसि गङ्गोवाच लोको पुत्रस्य न स्वस्था लुप्तपिण्डोदकक्रियाः पितरोऽधः पतन्तीति श्रुत्वा स्वामिन् बिभेम्यहं भवेग्रे मे सुपुत्राप्त्या गतिर्भूयादितीच्छया सर्वेशतेर्चनं कुर्वे पाहि मां करुणानिधे श्रीगुरुरुवाच कर्मावर्तेन मायाब्धौ क्व भ्रमिष्यसि वेत्सि किं क्वेयं तत्र स्मृतिस्तेऽत्र पुत्रौ गङ्गे भविष्यतः तच्छ्रुत्वा पल्लवे ग्रन्थिं बद्धोचे पुत्रवत्यहो निष्कला जातिवन्ध्यापि भवेयं त्वत्प्रसादतः व्रततीर्थार्चने यातं वयो मे पुत्रकामया विशेषात् सेवितोऽश्वत्थो मौर्ख्याद्दास्यति किं स मे श्रीगुरुरुवाच ब्रह्मनारदसंवादं शृण्वात्थ यदसत्तु तत् नारदाश्वत्थमूलेऽहं मध्ये जोग्रे शिवः पुनः अवाक्प्रत्यगुदक्षाखास्त्रयाणां प्राक्समास्सुराः तीर्थाब्धयश्चाङ्कुरेषु गोयज्ञर्षिश्रुतिद्विजाः ओङ्कारोङ्घ्र्यन्तशीर्षस्थ इत्यश्वत्थोऽस्त्यसंस्कृतः नार्च्यः संस्कृत्य मौञ्जुक्तकालेऽस्मिन् सत्क्षणेऽर्चयेत् नार्कारशुक्रनिट्सन्ध्या कुयुक्पर्वादिषु स्पृशेत् वर्णित्वमौनसत्त्वाढ्यो भजेन्नामुं वधूरपि
तत्तले गोविशालिप्ते रञ्जिते स्वस्ति वाचयेत्। संस्नाप्य सप्तकलशैः पूजयेत् स्वाधिकारतः। ध्यात्वाष्टबाहुं श्रीविष्णुरूपमावेष्ट्य वाससा। नाममन्त्रैर्मन्दगत्या शक्त्या कार्याः प्रदक्षिणाः। नमेत् प्रदक्षिणायास्तु भक्त्याद्यन्तसमाप्तिषु। पदे पदे मेधफलं दैन्यर्नार्त्यघतापहृत्। ग्रहार्तिघ्नं सौरिवारे तन्नामोच्चारणं तरोः। सदेशे पैतिनुः कालमृत्युरौद्रमनोर्जपात्। तत्रातिफलदा ब्रह्मभुज्या प्लुतिजपाध्वराः। पुत्रादिकामसिद्ध्यै विलम्बोक्षय्य पुण्यदात्। येनेह स्थापितोऽश्वत्थस्तेन स्वस्थापितं कुलं। येन छिन्नोऽपि वंशस्वस्तेन छिन्नो न संशयः। प्रदक्षिणा दशांशेन हवनं तद्दशांशतः। कृत्वा ब्रह्मभुजिं दद्याद्धैमाश्वत्थार्थगोतिलान्। सद्ब्रह्मभ्यो लभेदिष्टमित्यूचे नारदं विधिः। तस्मात्तं विधिना साध्विभजद्राक्सिद्धिदोऽस्ति सः। त्वं भीमामरजायोगे स्नात्वा षट्कूल उत्तमम्। सङ्गमस्थं भजाश्वत्थं सत्यं पुत्रौ भविष्यतः। तथा कुर्वेऽपि षष्ट्यब्दा मत्वोक्तिं तव वेदवत्। इत्युक्त्वा सेश्वराश्वत्थं पत्या भेजे यथाविधि। चतुर्थेऽह्नाः तत्स्वप्ने कृत्वाश्वत्थप्रदक्षिणाः। यद्दास्यति गुरुर्भुङ्क्ष्व भवेत् पुत्र इति द्विजः। साप्युत्थाय ततः स्नात्वा सङ्गमं प्राप्य सद्गुरुं। भक्त्या प्रदक्षिणीकृत्य साश्वत्थं प्रणनामः। दत्त्वा फले सतां प्राह दानं देहि समाप्य सत्। व्रतं प्रदक्षिणारूपं फले भुङ्क्ष्वेष्टकामदे। प्राग्युगेनेकपुत्रास्युरौरसो दत्तकस्त्विह। औरसस्तुत्तमोऽस्यास्य दर्शनं पितृमुक्तिदम्। तत्साध्वीहौरसौ पुत्रौ तारकौ ते भविष्यतः। मदर्चनफलं त्वेतन्न सन्देहोऽत्र शोभने। तथेत्युक्त्वापि सा गेहं गत्वा चक्रे यथोदितं। निष्कलाप्युतुमत्यासीन्निस्सीममहिमा प्रभोः। शुद्ध्यूर्ध्वं सह पत्यैत्य सा प्रपूज्य गुरुं मुदा। गृहं गत्वा दधौ गर्भं तन्निशीशप्रसादतः। स्वतन्त्रसंविद् भगवान् लीलां को वेत्ति यत्स्तुतौ। द्विसहस्ररसज्ञोऽपि कुण्ठितश्चकिताश्रुतिः। वलीपलितवेपैर्यद्देहो विद्धो जराकृशः। साधत्तगर्भमित्यन्ये प्रशशंसुः परस्परं। तद्भर्ता सोमनाथस्तु प्रीत्या पुंसवनादिकाः। क्रियाव्यधात्क्रमात् पुत्रीं काले सौशीत्ततः सती। तदेयं कन्यका साध्वी सच्छीलगुणशालिनी। भविष्यति कुलोद्धर्त्री पुत्राढ्येत्याह दैववित्। तच्छ्रुत्वा सद्विजेभ्यो दादर्थवस्त्रादिकं द्विजः। प्रापतुर्द्वादशेऽह्नीशं कन्यामादाय जम्पति। तत्पादाब्जान्तिकं कन्यां
संस्थाप्योचे प्रणम्य सा संसृतिस्थजरद्वन्द्यद्रुमस्ते फलितो दृशा सेव्यते फलितोऽपि द्रुः पान्थैश्चेत् सुफलो वरं वन्ध्योऽपि मोघफलत इति भातीशवेत्सि तत् तच्छ्रुत्वा सस्मितं कन्यामादायेशो जगादतौ शीलधिगुणपुत्राढ्या भवेत् साध्व्यखिलार्चिता कन्या लब्धोत्तमेयं वां पुत्रेच्छा चेद्भवेत् सुतः मूर्खः शतायुर्वाल्पायुर्विद्वान् वां कतरः प्रियः सार्भो विद्वान् प्रियोऽल्पायुरपीत्युचतुरप्युभौ तथेत्युक्त्वा ससापत्यौ गमयामास तौ प्रभुः गर्भं साप्यल्पकालेन धृत्वा सूतसुतं शुभम् श्रद्धया निष्कलाप्येवं पुत्रौ लेभेथ किं वद दण्डकुण्डीकरं शान्तं काषायाच्छादनं सदा ध्यायन्तौ यतिरूपं तं दम्पतीमुक्तिमापतुः विद्याविनयवान् भूत्वा पितृशुश्रूषणोद्यतः धार्मिकः पञ्चपुत्रांस्तत्पुत्रो लब्ध्वामृतं ययौ कन्यापीशप्रसादात् सा दीक्षितस्य सती शुभा भूत्वा गुरुक्तवद्ब्रह्मवादिनी प्राप सद्गतिम् एवं गुरुप्रभावोऽयं श्रद्धादृष्ट्यैव दृश्यते सद्भक्तैर्नत्वभक्तैः स जन्मान्धैरिव भास्करः श्रद्धा भक्त्यैव सुलभा गुरुवाक्यानुवर्तिनाम् उभयी सिद्धिरप्यन्यच्चित्रं तच्चेष्टितं शृणु तत्रैत्यनरहर्याख्यो विप्रः कुष्ठी जगद्गुरुं प्रणतः शरणं प्राप्य प्रावोचद्गद्गदाक्षरः हरे शम्भो परानन्दमूर्ते जय जयाच्युत भक्तवत्सल ते कीर्तिं श्रुत्वा त्राप्तोऽस्मि सद्गुरो यजुर्विदोऽपि मे तुण्डं केऽपि नेक्षन्ति कुष्ठिनः तीर्थार्चनजपैः कुष्ठं तन्मे नापैत्यघात्मनः कृपया ते पयायात्तदिति मत्वा गतोऽस्म्यहं नास्ति चेत् तत्प्रतीकारः शंसाग्रे सूंस्त्यजामि ते तच्छ्रुत्वा प्राक्तनाघोत्थं कुष्ठं नश्येदिति प्रभुः प्रोक्त्वा शुष्कौदुम्बरैधो दृष्ट्वा वोचत्स कुष्ठिनं मद्वाक्ये भक्तिमांश्चेत् तत्काष्ठमारोप्य सङ्गमे भज पल्लविते तस्मिन् क्षुद्धो कुष्ठो भविष्यसि ओमित्युक्त्वा तदारोप्य श्रद्धा भक्त्या ससङ्गमे भेजे दत्त्वा धारबन्धं परितोम्बुनिषेचनैः कृपास्य सद्यस्तव शुद्ध्यभावादुक्तं फलं कष्टमिदं कुतोऽस्मिन् शङ्काङ्कुरस्यात इदं त्यजेति जनैर्निषिद्धोऽप्यभजत् सदेध्मम् तदैत्यते गुरुं प्राहुर्भवद्वाक्याद्विजोजरत् भजतीध्मं बोधयतं मरिष्यत्युपवासतः श्रीगुरुरुवाच करोति साधु तद्विप्रो दृढभक्त्या तरिष्यति भक्तिर्हितारकात्रैव भवसिन्धुनिमज्जतः मन्त्रे तीर्थे द्विजे देवे दैवज्ञे भिषजे गुरौ यादृशी भावना यस्य
तस्य सिद्धिस्तु तादृशी। वच्मि सूतर्षि संवादं प्राग्वृत्तं दृढभक्तिदं ऋषीन् सूतो जगादेदं सिंहकेतुनृपात्मजः। धनञ्जयाख्यः पाञ्चाल एकदा वनमभ्यगात् दृष्ट्वा समृगयाश्रान्तस्तत्र जीर्णं शिवालयम्। तस्थौ तत्र क्षणं साकं शबरेणानुयायिना दृष्ट्वा लिङ्गानि रम्याणि दूतः प्राह नृपं गृहे। लिङ्गं नीत्वा पूजयितुं काङ्क्षे ज्ञोऽस्म्यनुशाधि मां यदा ज्ञापयसे देव दृढभक्त्या करोमि तत्। राजपुत्र उवाच संस्थाप्य सत्स्थले लिङ्गं शुचिर्भूत्वा स्त्रियान्वितः भक्त्या पूजयमत्वेषमुपचारैर्यथाविधि। चिताभस्मान्वहं देयं दत्तान्नं भुङ्क्ष्व भार्यया प्रसादबुद्ध्येत्युक्त्वा स पूजाविधिमुपादिश। सोऽपि तुष्टो गृहीत्वैकं लिङ्गं गत्वा गृहं स्त्रिया भेजे यथोपदेशं तद्भस्मादात् प्रत्यहं मुदा। भस्मैकस्मिन् दिने क्वापि न लेभे भूत्सदुर्मनाः तद्भार्या प्राह मां दग्ध्वा शम्भवेऽर्पय भस्म तत्। शरीरं कृमिविड्भस्मरूपान्तं क्षणभङ्गुरं तत्साफल्यं कुरु हरे भस्मार्पणनिमित्ततः। शबर उवाच तिष्ठत्स्विनक्ष्माग्निषु साक्षिषु प्रिये भर्तृत्वमाश्रित्य वृतास्यदोऽन्यथा। कुर्यां कथं तन्वि किशोरि बालिके भो साध्व्यलब्धैहिकसौख्य उत्तमे। सा प्राह मोहो वितथोऽयमध्रुवे येन ध्रुवं साहजिकं प्रसाध्यते। तत्साधयास्मिन् परकीयकल्पना नास्त्येव तेऽर्धाङ्गविभाग्यदो वपुः। प्रोक्ते सुयुक्ते प्रियया तथेत्यसौ प्रोक्त्वा गृहे तामवरुध्य सालयां दग्ध्वार्पयद्भस्म शिवाय नित्यवद्भ्रान्त्या प्रसादक्षण आह्वयत् प्रियां। दग्धापि साह्वानत आपपूर्ववत् तां सद्मचालोक्य सशङ्कितोऽब्रवीत्। दग्धापि गेहेन सहागता कथं सुप्तोत्थितास्मीति शबर्युवाच तम्। शम्भुप्रभावोऽस्त्विति तेन भाषिते द्राक्प्रादुरासीन्निजरूपधृक्शिवः। दौष्कुल्यदोषं परिहृत्य दर्शनात् ताभ्यां शिवोदादुभयत्र काङ्क्षितं। भक्तेः प्रभावोऽयमियान्न किञ्चित् फलत्युते भक्तिमतोऽस्य सिद्ध्येत्। भक्त्येष्टमित्याह सतान् कदाचिद् गच्छन् प्रभुस्नातुममुं ददर्श। तं तादृशं प्रेक्ष्य कमण्डलुस्थक्षीरेण तत्प्रोक्ष्य स शुष्ककाष्ठं ददर्श सद्दिव्यदृशा तदेध्मे सद्योऽङ्कुराभूरिश आविरासन्। दिव्यं स्वधामाङ्कुरितं च काष्ठमदृष्टकुष्ठोऽग्रत आस्थितं तं दृष्ट्वा स काष्ठार्पितदृष्टिमीशं तुष्टावसत्प्रेमभरानताङ्गः। कोट्यर्कभं कोटिषु चन्द्रशान्तं विश्वाश्रयं देवगणार्चिताङ्घ्रिं
भक्तप्रियं त्वात्रिसुतं वरेण्यं वन्दे नृसिंहेश्वर पाहि मां त्वं। मायातमोर्कं विगुणं गुणाढ्यं श्रीवल्लभं स्वीकृतभिक्षुवेषं सद्भक्तसेव्यं वरदं वरिष्ठं वन्दे नृसिंहेश्वर पाहि मां त्वं। कामादिषण्मत्तगजाङ्कुशं त्वामानन्दकन्दं परतत्त्वरूपं सद्धर्मगुप्त्यै विधृतावतारं वन्दे नृसिंहेश्वर पाहि मां त्वं। सूर्येन्दुगुं सज्जनकामधेनुं मृषोद्य पञ्चात्मकविश्वमस्मात् उदेति यस्मिन् रमतेस्तमेति वन्दे नृसिंहेश्वर पाहि मां त्वं। रक्ताब्जपत्रायतकान्तनेत्रं सद्दण्डकुण्डीपरिहापिताघं श्रितस्मितज्योत्स्नमुखेन्दुशोभं वन्दे नृसिंहेश्वर पाहि मां त्वं। नित्यं त्रयीमृग्यपदाब्जधूलिं निनादसद्बिन्दुकलास्वरूपं त्रितापतप्ताश्रितकल्पवृक्षं वन्दे नृसिंहेश्वर पाहि मां त्वं। दैन्याधिभिः कष्टदवाग्निमीड्यं योगाष्टकज्ञानसमर्पणोत्कं कृष्णानदीपञ्चसरिद्युतिस्थं वन्दे नृसिंहेश्वर पाहि मां त्वम्। अनादिमध्यान्तमनन्तशक्तिमतर्क्यभावं परमात्मसंज्ञं व्यतीतवाग्हृत्पथमद्वितीयं वन्दे नृसिंहेश्वर पाहि मां त्वम्। स्तोत्रे क्वते मेस्त्युरुगाय शक्तिश्चतुर्मुखो वै विमुखोऽत्र जातः स्तुवन्द्विजिह्वो भवदीश्वर त्वां सहस्रवक्त्रश्चकितोऽपि वेदः। स्तुत्वैवं प्रणतिश्चक्रे तमाश्वास्याब्रवीद्विभुः मत्प्रसादान्महत्त्वश्रीकीर्तिसत्पुत्रवान् भव। शिष्योत्तमत्वं योगज्ञो भविष्यसि कुलं च ते त्वद्वद्भविष्यत्यानीयवधूं तिष्ठध्रुवं त्विह। तथेत्युक्त्वा द्विजो भार्यामानीय सतया सह तत्र तस्थौ ततो लेभे पुत्रान् पुत्रीं ससत्तमान्। विद्यासरस्वती मन्त्रं गुरुदत्तं जपन्वरं भेजे गुरुं भवासक्तो जीवन्मुक्तो भवद्विजः। तत्कुलं चापि तत्तुल्यं तद्भक्तिमहिमात्वियान् त्वत्पूर्वजोऽपि तत्तुल्यस्तस्मात् ते मतिरीदृशी। श्रीगुरोस्तु प्रसादोऽयं भविष्यत्यपि ते कुले वर्धमानः सदैवेति संविन्मे ब्राह्मणध्रुवा। इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते भक्तियोगे सिद्धनामधारकसंवादे भक्तिमहिमावर्णनं नाम 19। अवधूतचिन्तन श्रीगुरुदेवदत्त।